आपको एक बात बताता हूँ। नारायण भगवान ने तो हिमालय में मानसरोवर में कमल तोड़ तोड़ के चढ़ाए। कम से कम हम भाव पुष्प तो चढ़ा सकते हैं। ऐसे भाव करिए कि आपके हाथ में एक सोने की थाली है, उसमें 1000 कमल है और आप एक एक कमल लेके भगवान के दिव्य ज्योतिर्स्वरूप पर चढ़ा रहे हैं और प्रसन्न होके भगवान आपके सिर पर हाथ रख के आपको खूब आशीर्वाद दे रहे हैं। ऐसे भाव करके ये नाम सुनिए, ये भाव आपको जरूर अति विशेष लाभ प्रदान करेगा। ऐसे भाव करके आप भी एक एक पुष्प चढ़ाइए, एक एक पुष्प चढ़ाइए और नाम सुनते जाइए, आपका भी कल्याण हो जाएगा। ओम स्थिराय नमः, ओम स्थानवे नमः, ओम प्रभवे नमः, ओम भीमाय नमः, ओम प्रभराय नमः, ओम वरदाय नमः, ओम वराय नमः, ओम सर्वात्मने नमः, ओम सर्वविज्ञाताय नमः, ओम सर्वस्मै नमः, ओम सर्वकराय नमः, ओम भवाय नमः, ओम जटिने नमः, ओम चर्मिणे नमः, ओम शिखण्डिने नमः, ओम सर्वांगाय नमः, ओम सर्वभावनाय नमः, ओम हराय नमः, ओम हरिणाक्षाय नमः, ओम सर्वभूतहराय नमः, ओम वृत्तये नमः, ओम प्रभवे नमः, ओम निवृत्तये नमः, ओम नियताय नमः, ओम शाश्वताय नमः, ओम ध्रुवाय नमः, ओम श्मशानवासिने नमः, ओम भगवते नमः, ओम केचराय नमः, ओम गोचराय नमः, ओम आनंदाय नमः, ओम अभिवाद्याय नमः, ओम महाकर्मणे नमः, ओम तपस्विने नमः, ओम भूतभावनाय नमः, ओम उन्मत्तवेश प्रचन्नाय नमः, ओम सर्वलोक प्रजापतये नमः, ओम महारूपाय नमः, ओम महाकायाय नमः, ओम वृषरूपाय नमः, ओम महायशसे नमः, ओम महात्मने नमः, ओम सर्वभूतात्मने नमः, ओम विश्वरूपाय नमः, ओम महाहणवे नमः, ओम लोकपालाय नमः, ओम अंतर्हितात्मने नमः, ओम प्रसादाय नमः, ओम हयगर्तभये नमः, ओम पवित्राय नमः, ओम महते नमः, ओम नियमाय नमः, ओम नियमाश्रिताय नमः, ओम सर्वकर्मणे नमः, ओम स्वयंभूताय नमः, ओम आदये नमः, ओम आदिकराय नमः, ओम निधये नमः, ओम सहस्राक्षाय नमः, ओम विशालाक्षाय नमः, ओम सोमाय नमः, ओम नक्षत्र साधकाय नमः, ओम चंद्राय नमः, ओम सूर्याय नमः, ओम शनये नमः, ओम केतवे नमः, ओम ग्रहाय नमः, ओम ग्रहपतये नमः, ओम वराय नमः, ओम अत्रये नमः, ओम अत्रया नमस्कर्त्रे नमः, ओम मृगबाणार्पणाय नमः, ओम अनगाय नमः, ओम महातपसे नमः, ओम घोरतपसे नमः, ओम अधीनाय नमः, ओम दीनसाधकाय नमः, ओम संवत्सराय नमः, ओम मासाय नमः, ओम प्रमाणाय नमः, ओम परमतपसे नमः, ओम योगिने नमः, ओम योज्याय नमः, ओम महाबीजाय नमः, ओम महारेतसे नमः, ओम महाबलाय नमः, ओम सुवर्णरेतसे नमः, ओम सर्वज्ञाय नमः, ओम सुबीजाय नमः, ओम बीजभागनाय नमः, ओम दशभागवे नमः, ओम अनिमिषाय नमः, ओम नीलकंठाय नमः, ओम उमापतये नमः, ओम विश्वरूपाय नमः, ओम स्वयं श्रेष्ठाय नमः, ओम बलवीराय नमः, ओम अबलाय नमः, ओम गणाय नमः, ओम गणकर्त्रे नमः, ओम गणपतये नमः, ओम दिग्वाससे नमः, ओम कामाय नमः, ओम मंत्रविदे नमः, ओम परमाय नमः, ओम मंत्राय नमः, ओम सर्वभावकराय नमः, ओम हराय नमः, ओम कमण्डलूधराय नमः, ओम दन्विने नमः, ओम बाणहस्ताय नमः, ओम कपालवते नमः, ओम असनिने नमः, ओम शतग्निने नमः, ओम खङ्गिने नमः, ओम पट्टिचिने नमः, ओम आयुधिने नमः, ओम महते नमः, ओम शुभहस्ताय नमः, ओम स्वरूपाय नमः, ओम तेजसे नमः, ओम तेजस्करनिधये नमः, ओम उष्णीषिणे नमः, ओम सुवक्त्राय नमः, ओम उदग्राय नमः, ओम विनताय नमः, ओम दीर्घाय नमः, ओम हरिकेशाय नमः, ओम सुतीर्थाय नमः, ओम कृष्णाय नमः, ओम शुकालरूपाय नमः, ओम सिद्धार्थाय नमः, ओम मुण्डाय नमः, ओम सर्वशुभकराय नमः, ओम अजाय नमः, ओम बहुरूपाय नमः, ओम गन्धधारिणे नमः, ओम कपर्दिने नमः, ओम ऊर्ध्वरेतसे नमः, ओम ऊर्ध्वलिंगाय नमः, ओम ऊर्ध्वशायिने नमः, ओम नभस्थलाय नमः, ओम त्रिजटाय नमः, ओम चौरवाससे नमः, ओम रुद्राय नमः, ओम सेनापतये नमः, ओम विभवे नमः, ओम अहश्चराय नमः, ओम नक्तञ्चराय नमः, ओम दिग्ममन्यवे नमः, ओम सुवर्चसे नमः, ओम गजग्ने नमः, ओम दैत्यग्ने नमः, ओम कालाय नमः, ओम लोकदात्रे नमः, ओम गुणाकराय नमः, ओम सिंहशार्दूलरूपाय नमः, ओम आर्धचर्माम्बरावृताय नमः, ओम कालयोगिने नमः, ओम महानादाय नमः, ओम सर्वकामाय नमः, ओम चतुष्पदाय नमः, ओम निशाचराय नमः, ओम प्रेतचारिणे नमः, ओम भूतचारिणे नमः, ओम महेश्वराय नमः, ओम बहुभूताय नमः, ओम बहुधराय नमः, ओम स्वर्बाणवे नमः, ओम अमिताय नमः, ओम गतये नमः, ओम नृत्यप्रियाय नमः, ओम नित्यनर्ताय नमः, ओम नर्तकाय नमः, ओम सर्वलालसाय नमः, ओम घोराय नमः, ओम महातपसे नमः, ओम पाशाय नमः, ओम नित्याय नमः, ओम गिरिरुहाय नमः, ओम नभसे नमः, ओम। सहस्रहस्ताय नमः बम विजयाय नमः बम व्यवसायाय नमः बम अतीन्द्रियाय नमः बम अकर्षणाय नमः बम दर्शनात्मने नमः बम यज्ञज्ञे नमः बम कामनाशकाय नमः बम दक्षयागापहारिणे नमः बम सुमहाय नमः बम मध्यमाय नमः बम तेजोपहारिणे नमः बम बलग्ने नमः बम मुदिताय नमः बम अर्थाय नमः बम अजिताय नमः बम अपराय नमः बम गंभीराय नमः बम गभीराय नमः बम गभीरबलवागनाय नमः बम न्यग्रोधरूपाय नमः बम न्यग्रोधाय नमः बम वृक्षकर्णस्थितये नमः बम विभवे नमः बम सुतीक्ष्णदशनाय नमः बम महाकायाय नमः बम महाननाय नमः बम विश्वक्षेणाय नमः बम हरये नमः बम यज्ञाय नमः बम संयुगापीडवागनाय नमः बम तीक्ष्णदापाय नमः बम हर्यस्वाय नमः बम सहाय नमः बम कर्मकालविदे नमः बम विष्णुप्रसादिताय नमः बम यज्ञाय नमः बम समुद्राय नमः बम बडवामुखाय नमः बम हुतासनसहाय नमः बम प्रशांतात्मने नमः बम हुतासनाय नमः बम उग्रतेजसे नमः बम महातेजसे नमः बम जन्याय नमः बम विजयकालविदे नमः बम ज्योतिषामयनाय नमः बम सिद्धाय नमः बम सर्वविग्रहाय नमः बम शिखिने नमः बम मुण्डिने नमः बम जटिने नमः बम ज्वालिने नमः बम मूर्तिजाय नमः बम मूर्धकाय नमः बम बलिने नमः बम वेणविने नमः बम पणविने नमः बम तालिने नमः बम कलिने नमः बम कालकटङ्कटाय नमः बम ॐ नक्षत्र विग्रहमतये नमः बम गुणबुद्धये नमः बम लयाय नमः बम अगमाय नमः बम प्रजापतये नमः बम विश्वबाहवे नमः बम विभागाय नमः बम सर्वगाय नमः बम अमुकाय नमः बम विमोचनाय नमः बम सुसरणाय नमः बम हिरण्यकवचोद्भवाय नमः बम नेत्रजाय नमः बम बालचारिणे नमः बम महिचारिणे नमः बम स्तुत्याय नमः बम सर्वतूर्यनिनादिने नमः बम सर्वतोद्यपरिग्रहाय नमः बम व्यालरूपाय नमः बम गुहावासिने नमः बम गुहाय नमः बम मालिने नमः बम तरंगविदे नमः बम त्रिदशाय नमः बम त्रिकालदृशे नमः बम सर्वकर्मबन्ध विमोचनाय नमः बम असुरेन्द्राणां बन्धनाय नमः बम युधशत्रुविनाशने नमः बम सांख्यप्रसादाय नमः बम दुर्वाससे नमः बम सर्वसाधुनिषेविताय नमः बम प्रस्कन्दनाय नमः बम विभागज्ञाय नमः बम अतुल्याय नमः बम यज्ञभागविदे नमः बम सर्वचारिणे नमः बम सर्ववासाय नमः बम दुर्वाससे नमः बम वासवाय नमः बम अमराय नमः बम हेमाय नमः बम हेमकराय नमः बम अयज्ञ सर्वधारिणे नमः बम धरोत्तमाय नमः बम लोहिताक्षाय नमः बम महाक्षाय नमः बम विजयाक्षाय नमः बम विशारदाय नमः बम सर्वकामदाय नमः बम सर्वकालप्रसादाय नमः बम शुबलाय नमः बम बलरूपदृशे नमः बम संग्रहाय नमः बम निग्रहाय नमः बम कर्त्रे नमः बम सर्पचीरनिवासाय नमः बम मुख्याय नमः बम अमुख्याय नमः बम देहाय नमः बम काहलये नमः बम सर्वकामवराय नमः बम सर्वदाय नमः बम सर्वतोमुखाय नमः बम आकाश निर्विरूपाय नमः बम निपातिने नमः बम अवशाय नमः बम खगाय नमः बम रौद्ररूपाय नमः बम अंशवे नमः बम आदित्याय नमः बम बहुरश्मये नमः बम सुवर्चसिने नमः बम वसुवेगाय नमः बम महावेगाय नमः बम मनोवेगाय नमः बम निशाचराय नमः बम सर्वभाषिणे नमः बम श्रियाभाषिणे नमः बम उपदेशकराय नमः बम अकराय नमः बम मुनये नमः बम आत्मनिरालोकाय नमः बम संभग्नाय नमः बम सहस्रदाय नमः बम पक्षिणे नमः बम पक्षरूपाय नमः बम अतीन्द्रियाय नमः बम विशाम्पतये नमः बम उन्मादाय नमः बम मदनाय नमः बम कामाय नमः बम अश्वत्थाय नमः बम अर्थकराय नमः बम यशसे नमः बम वामदेवाय नमः बम वामाय नमः बम प्राच्ये नमः ओम दक्षिणाय नमः बम वामनाय नमः बम सिद्धयोगिने नमः बम महर्षये नमः बम सिद्धार्थाय नमः बम सिद्धसाधकाय नमः बम भिक्षणवे नमः बम भिक्षुरूपाय नमः बम विपनाय नमः बम मृदवे नमः बम अव्ययाय नमः बम महासेनाय नमः बम विशाखाय नमः बम षष्ठिभागाय नमः बम गवां पतये नमः बम वज्रहस्ताय नमः बम विष्कम्बिने नमः बम चमुस्तंभनाय नमः बम वृत्तावृत्तकराय नमः बम तालाय नमः बम मदवे नमः बम मधुकलोचनाय नमः बम वाचस्पत्याय नमः बम वाचसनाय नमः बम पूजिताय नमः बम ब्रह्मचारिणे नमः बम लोकचारिणे नमः बम सर्वचारिणे नमः बम विचारविदे नमः बम ईशानाय नमः बम ईश्वराय नमः बम कालाय नमः बम निशाचारिणे नमः बम पिनाकदृशे नमः बम निमित्तस्थाय नमः बम निमिताय नमः बम नंदये नमः बम नंदिकराय नमः बम हरये नमः बम नंदीश्वराय नमः बम नंदिने नमः बम नंदराय नमः बम नंदिवर्धनाय नमः बम बकहारिणे नमः बम निहंत्रे नमः बम कालाय नमः बम ब्रह्मणे नमः बम पितामहाय नमः बम चतुर्मुखाय नमः बम महालिंगाय नमः बम चारुलिंगाय नमः बम लिंगाध्यक्षाय नमः बम सुराध्यक्षाय नमः बम योगाध्यक्षाय नमः बम युगावहाय नमः बम बीजाध्यक्षाय नमः बम बीजकर्त्रे नमः बम अध्यात्मानुगताय नमः बम बलाय नमः बम इतिहासाय नमः बम संकल्पाय नमः बम। ओम गौतमाय नमः ओम निशाकराय नमः ओम दंभाय नमः ओम अदंभाय नमः ओम वैदंभाय नमः ओम वश्याय नमः ओम वशकराय नमः ओम कलये नमः ओम लोककर्त्रे नमः ओम पशुपतये नमः ओम महाकर्त्रे नमः ओम अनौषधाय नमः ओम अक्षराय नमः ओम परब्रह्मणे नमः ओम बलवते नमः ओम शक्राय नमः ओम नीतये नमः ओम अनीतये नमः ओम शुद्धात्मने नमः ओम मान्याय नमः ओम शुद्धाय नमः ओम गतागताय नमः ओम बहुप्रसादाय नमः ओम सुष्वप्नाय नमः ओम दर्पणाय नमः ओम अमित्रजिते नमः ओम वेदकराय नमः ओम मंत्रकराय नमः ओम विदुषे नमः ओम समरमर्दनाय नमः ओम महामेघनिवासिने नमः ओम महाघोराय नमः ओम वंशिने नमः ओम कराय नमः ओम अग्निज्वालाय नमः ओम महाज्वालाय नमः ओम अतिधूम्राय नमः ओम हुताय नमः ओम हविषे नमः ओम वृषणाय नमः ओम शंकराय नमः ओम वर्चस्विने नमः ओम धूमकेतनाय नमः ओम नीलाय नमः ओम मंगलुप्ताय नमः ओम शोभनाय नमः ओम निरवग्रहाय नमः ओम स्वस्तिदाय नमः ओम स्वस्ति बाबाय नमः ओम भागिने नमः ओम भागकराय नमः ओम लघवे नमः ओम उत्संगाय नमः ओम महांगाय नमः ओम महागर्भपरायणाय नमः ओम कृष्णवर्णाय नमः ओम सुवर्णाय नमः ओम सर्वदेवीनामिन्द्रियाय नमः ओम महापादाय नमः ओम महाहस्ताय नमः ओम महाकायाय नमः ओम महायशसे नमः ओम महामूर्ते नमः ओम महामात्राय नमः ओम महानेत्राय नमः ओम निशालयाय नमः ओम महान्तकाय नमः ओम महाकर्णाय नमः ओम महोष्टाय नमः ओम महाहनवे नमः ओम महानाशाय नमः ओम महाकम्बवे नमः ओम महाग्रीवाय नमः ओम श्मशानवाजे नमः ओम महाभक्षसे नमः ओम महोरस्काय नमः ओम अंतरात्मने नमः ओम मृगालयाय नमः ओम लंबनाय नमः ओम लंबितोष्टाय नमः ओम महामायाय नमः ओम भयोनिधये नमः ओम महादंताय नमः ओम महादंशाय नमः ओम महाजिह्वाय नमः ओम महामुखाय नमः ओम महानकाय नमः ओम महारोम्णे नमः ओम महाकेशाय नमः ओम महाजटाय नमः ओम प्रसन्नाय नमः ओम प्रसादाय नमः ओम प्रत्ययाय नमः ओम गिरिशाधनाय नमः ओम स्नेहनाय नमः ओम स्नेहनाय नमः ओम अजिताय नमः ओम महामुनये नमः ओम वृक्षाकाराय नमः ओम वृक्षकेतवे नमः ओम अनलाय नमः ओम वायुवाहनाय नमः ओम गण्डनिले नमः ओम मेरुदाम्ने नमः ओम देवाधिपतये नमः ओम अथर्वशीर्षाय नमः ओम श्यामाश्याय नमः ओम वृक्षसहस्रामितेक्षणाय नमः ओम यजुपादभुजाय नमः ओम गुह्याय नमः ओम प्रकाशाय नमः ओम जंगमाय नमः ओम अमोघार्थाय नमः ओम प्रसादाय नमः ओम अभिगम्याय नमः ओम सुदर्शनाय नमः ओम उपकाराय नमः ओम प्रियाय नमः ओम सर्वाय नमः ओम कनकाय नमः ओम कांचनचभये नमः ओम नाभये नमः ओम नंदिकराय नमः ओम बाबाय नमः ओम पुष्करस्तपतये नमः ओम स्थिताय नमः ओम द्वादशाय नमः ओम त्रासनाय नमः ओम आद्याय नमः ओम यज्ञाय नमः ओम यज्ञसमाहिताय नमः ओम नक्ताय नमः ओम कलये नमः ओम कालाय नमः ओम मकराय नमः ओम कालपूजिताय नमः ओम सगनाय नमः ओम गणकाराय नमः ओम भूतभागणसारथे नमः ओम भस्मतयाय नमः ओम भस्मगोत्रे नमः ओम भस्मभूताय नमः ओम दर्भे नमः ओम गणाय नमः ओम लोकपाय नमः ओम अलोकाय नमः ओम महात्मने नमः ओम सर्वपूजिताय नमः ओम शुक्लाय नमः ओम त्रिशुक्लाय नमः ओम संपन्नाय नमः ओम शुचये नमः ओम भूतनिषेविताय नमः ओम आश्रमस्थाय नमः ओम क्रियावस्थाय नमः ओम विश्वकर्मपतये नमः ओम वराय नमः ओम विशालशाखाय नमः ओम ताम्रोष्टाय नमः ओम अम्बुजाय नमः ओम सुनिश्चलाय नमः ओम कपिलाय नमः ओम कपिशाय नमः ओम शुक्लाय नमः ओम आयुषे नमः ओम पराय नमः ओम अपराय नमः ओम गंधर्वाय नमः ओम अदितये नमः ओम तार्क्षाय नमः ओम स्विज्ञेयाय नमः ओम सुशारदाय नमः ओम परस्पदाय नमः ओम देवाय नमः ओम अनुकारिणे नमः ओम सुबन्धवाय नमः ओम तुम्बवीनाय नमः ओम महाक्रोधाय नमः ओम ऊर्ध्वरेतसे नमः ओम जलेशयाय नमः ओम उग्राय नमः ओम वंशकराय नमः ओम वंशाय नमः ओम वंशनाथाय नमः ओम आनंदिताय नमः ओम सर्वांगरूपाय नमः ओम मायाविने नमः ओम सुहृदयाय नमः ओम अनिलाय नमः ओम अनलाय नमः ओम बंधनाय नमः ओम बंधकर्त्रे नमः ओम सुबंधन विमोचनाय नमः ओम सयज्ञारे नमः ओम सकामारे नमः ओम महादंष्टाय नमः ओम महायुधाय नमः ओम बहुधा निंदिताय नमः ओम सर्वाय नमः ओम शंकराय नमः ओम शंकराय नमः ओम अगणाय नमः ओम अमरेशाय नमः ओम महादेवाय नमः ओम विश्वदेवाय नमः ओम सुरारिग्ने नमः ओम अहिर्बुध्न्याय नमः ओम अनिलाभाय नमः ओम चेकिताय नमः ओम अभिषे नमः ओम अजैकपाते नमः ओम कपालिने नमः ओम त्रिशंकवे नमः ओम अजिताय नमः ओम शिवाय नमः ओम धन्वन्तरये नमः ओम धूमकेतवे नमः ओम स्कंदाय नमः ओम वैश्रवणाय नमः ओम दात्रे नमः ओम शक्राय नमः ओम विष्णवे नमः ओम भिन्नाय नमः ओम त्वष्ट्रे नमः ओम ध्रुवाय नमः ओम धराय नमः ओम प्रभावाय नमः ओम सबगर्भाय नमः ओम अर्यम्णे नमः ओम सवित्रे नमः ओम रवये नमः ओम उषंगवे नमः ओम विधात्रे नमः ओम मान्धात्रे नमः ओम भूतभावनाय नमः। नमः बम विभवे नमः बम वर्ण विभाविने नमः बम सर्वकाम गुणाभगाय नमः बम पद्मनाभाय नमः बम महागर्भाय नमः बम चंद्रवक्त्राय नमः बम अनिलाय नमः बम अनलाय नमः बम बलवते नमः बम उपशांताय नमः बम पुराणाय नमः बम पुण्यचंचमे नमः बम नित्याय नमः बम कुरुकर्त्रे नमः बम कुरुभाषिणे नमः बम पुरुहुताय नमः बम गुणौषधाय नमः बम सर्वासियाय नमः बम दर्भचारिणे नमः बम सर्वप्राणिपतये नमः बम देवदेवाय नमः बम सुखाशक्ताय नमः बम सदसते नमः बम सर्वरत्नविदे नमः बम कैलासगिरिवासिने नमः बम हिमद्वद्गिरिसन्त्रयाय नमः बम कूलहारिणे नमः बम कूलकर्त्रे नमः बम बहुविद्याय नमः बम बहुप्रदाय नमः बम मणिजाय नमः बम बदकिने नमः बम वृक्षाय नमः बम बकुलाय नमः बम चंदनाय नमः बम छंदाय नमः बम सारग्रीवाय नमः बम महाजत्रवे नमः बम अलोलाय नमः बम महोषधाय नमः बम सिद्धार्थकारिणे नमः बम छंदो व्याकरणोत्तर सिद्धार्थाय नमः बम सिंहनादाय नमः बम सिंहदंष्टाय नमः बम सिंहगाय नमः बम सिंहवागनाय नमः बम प्रभावात्मने नमः बम जगत्कालस्थानाय नमः बम लोकहिताय नमः बम तरवे नमः बम सारंगाय नमः बम नवचक्रांगाय नमः बम केतुमालिने नमः बम सुभायनाय नमः बम भूतालयाय नमः बम भूतपतये नमः बम अहोरात्राय नमः बम अनिंदिताय नमः बम सर्वभूत्रवाहित्रे नमः बम सर्वभूतनिलयाय नमः बम विभवे नमः बम भवाय नमः बम अमोघाय नमः बम संयताय नमः बम अश्वाय नमः बम भोजनाय नमः बम प्राणधारणाय नमः बम धृतिमते नमः बम अतिमते नमः बम दक्षाय नमः बम सत्कृताय नमः बम युगाधिपाय नमः बम गोपालाय नमः बम गोपतये नमः बम ग्रामाय नमः बम गोचर्म वसनाय नमः बम हरये नमः बम हिरण्यभागवे नमः बम प्रवेशिनां गुहाबालाय नमः बम प्रकृष्टार्य नमः बम महाहर्षाय नमः बम जितकामाय नमः बम जितेन्द्रियाय नमः बम गान्धाराय नमः बम सुभाषाय नमः बम तपस्सक्ताय नमः बम रतये नमः बम नराय नमः बम महागीताय नमः बम महानृत्याय नमः बम अप्सरोगण सेविताय नमः बम महाकेतवे नमः बम महादातवे नमः बम नैकसानुचराय नमः बम छलाय नमः बम आवेदनीयाय नमः बम आदेशाय नमः बम सर्वगंध सुखावहाय नमः बम तोरणाय नमः बम धारणाय नमः बम वाताय नमः बम परिदिने नमः बम पतिकेचराय नमः बम संयोगवर्धनाय नमः बम गुणाधिकवृद्धाय नमः बम अधिकवृद्धाय नमः बम नित्यात्मसहाय नमः बम देवासुरपतये नमः बम पत्ये नमः बम युक्ताय नमः बम युक्तभागवे नमः बम दिवि सुपर्वदेवाय नमः बम आषाढाय नमः बम सुषाढाय नमः बम ध्रुवाय नमः बम हरिणाय नमः बम हराय नमः बम आवर्तमान बपुचे नमः बम वसुश्रेष्ठाय नमः बम महापताय नमः बम विमर्श शिरोहारिणे नमः बम सर्वलक्षण रक्षिताय नमः बम अक्षरत्वयोगिने नमः बम सर्वयोगिने नमः बम महाबलाय नमः बम समाम्नायाय नमः बम असमाम्नायाय नमः बम तीर्थदेवाय नमः बम महारथाय नमः बम निर्जीवाय नमः बम जीवनाय नमः बम मंत्राय नमः बम शुभाक्षाय नमः बम बहुकर्कसाय नमः बम रत्नप्रभूताय नमः बम रत्नांगाय नमः बम महार्णवनिपानविदे नमः बम मूलाय नमः बम त्रिशूलाय नमः बम अमृताय नमः बम व्यक्ताव्यक्ताय नमः बम तपोनिधये नमः बम आरोगणाय नमः बम अधिरोधाय नमः बम शीलधारिणे नमः बम महायशसे नमः बम सेनाकल्पाय नमः बम महाकल्पाय नमः बम योगाय नमः बम युगकराय नमः बम हरये नमः बम युगरूपाय नमः बम महारूपाय नमः बम महागहनाय नमः बम बदाय नमः बम न्याय निर्वपणाय नमः बम पादाय नमः बम पंडिताय नमः बम अचलोपमाय नमः बम बहुमालाय नमः बम महामालाय नमः बम शशिहर सुलोचनाय नमः बम विस्तार लवणकूपाय नमः बम त्रियुगाय नमः बम सफलोदयाय नमः बम त्रिनेत्राय नमः बम ईशानांगाय नमः बम मणिविद्याय नमः बम जटाधराय नमः बम बिन्दवे नमः बम विसर्गाय नमः बम सुमुखाय नमः बम सराय नमः बम सर्वायुधाय नमः बम सहाय नमः बम निवेदनाय नमः बम सुखजाताय नमः बम सुगंधाराय नमः बम महाधनुषे नमः बम गंधपालि भगवते नमः बम सर्वकर्मोत्थानाय नमः बम मंताल बगुलभागवे नमः बम सकलाय नमः बम सर्वलोचनाय नमः बम तलस्थालाय नमः बम करस्थालिने नमः बम ऊर्ध्वसंहननाय नमः बम महते नमः बम छत्राय नमः बम सुच्छत्राय नमः बम विख्यातलोकाय नमः बम सर्वाश्रयक्रमाय नमः बम मुंडाय नमः बम विरूपाय नमः बम विकृताय नमः बम दंडिने नमः बम कुंडिने नमः बम विकुर्बाणाय नमः बम हर्यक्षाय नमः बम ककुबाय नमः बम वज्रिणे नमः बम शतजिह्वाय नमः बम सहस्रपदे नमः बम सहस्रमूर्ते नमः बम देवेन्द्राय नमः बम सर्वदेवमयाय नमः बम गुरवे नमः बम सहस्रबाहवे नमः बम सर्वांगाय नमः बम शरण्याय नमः बम सर्वलोककृते नमः बम पवित्राय नमः बम त्रिककुन्मन्त्राय नमः बम कनिष्ठाय नमः बम कृष्णपिङ्गलाय नमः बम ब्रह्मदण्ड विनिर्मात्रे नमः बम शतग्निवास शक्तिमते नमः बम पद्मगर्भाय नमः बम महागर्भाय नमः बम ब्रह्मगर्भाय नमः बम जलजोद्भवाय नमः बम गभस्तये नमः बम ब्रह्मकृते नमः बम ब्रह्मिणे नमः बम ब्रह्मविदे नमः बम ब्राह्मणाय नमः बम गतये नमः। नमः ओम अनंतरूपाय नमः ओम नैकात्मने नमः ओम स्वयंभुव दिग्मतेजसे नमः ओम ऊर्ध्वगात्मने नमः ओम पशुपतये नमः ओम गातरंहसे नमः ओम मनोजवाय नमः ओम चंदनिने नमः ओम पद्मनाडाग्राय नमः ओम सुरभ्युत्तारणाय नमः ओम नराय नमः ओम कर्णिकार महास्रग्मिने नमः ओम नीलमौलये नमः ओम पिनाकदृशे नमः ओम उमापतये नमः ओम उमाकांताय नमः ओम जाह्नवीदृशे नमः ओम उमात्माय नमः ओम वरवराहाय नमः ओम वरदाय नमः ओम वरेण्याय नमः ओम सुमहास्वनाय नमः ओम महाप्रसादाय नमः ओम दमनाय नमः ओम शत्रुघ्ने नमः ओम श्वेतपिंगलाय नमः ओम पीतात्मने नमः ओम परमात्मने नमः ओम प्रयतात्मने नमः ओम प्रधानदृशे नमः ओम सर्वपार्श्वमुखाय नमः ओम प्रयक्षाय नमः ओम सर्वधारणपराय नमः ओम चराचरात्मने नमः ओम सूक्ष्मात्मने नमः ओम अमृतघोरुषेश्वराय नमः ओम साध्यर्षे नमः ओम आदित्यवसवे नमः ओम विवस्वत्सवितृमृताय नमः ओम व्यासाय नमः ओम सर्वसुसंक्षेप विस्तराय नमः ओम पर्ययनराय नमः ओम कर्तवे नमः ओम संवत्सराय नमः ओम मासाय नमः ओम पक्षाय नमः ओम संख्या समापनाय नमः ओम कलाय नमः ओम काष्ठाय नमः ओम लवेभ्यो नमः ओम मात्राभ्यो नमः ओम मुहूर्ताक्षपाभ्यो नमः ओम क्षणेभ्यो नमः ओम विश्वक्षेत्राय नमः ओम प्रजाबीजाय नमः ओम लिंगाय नमः ओम आद्यनिर्गमाय नमः ओम सते नमः ओम असते नमः ओम व्यक्ताय नमः ओम अव्यक्ताय नमः ओम पित्रे नमः ओम मात्रे नमः ओम पितामहाय नमः ओम स्वर्गद्वाराय नमः ओम प्रजाद्वाराय नमः ओम मोक्षद्वाराय नमः ओम त्रिविष्टवाय नमः ओम निर्वाणाय नमः ओम आदनाय नमः ओम ब्रह्मलोकाय नमः ओम परागते नमः ओम देवासुर विनिर्मात्रे नमः ओम देवासुरपरायणाय नमः ओम देवासुरगुरवे नमः ओम देवाय नमः ओम देवासुर नमस्कृताय नमः ओम देवासुर महामात्राय नमः ओम देवासुरगणाश्रयाय नमः ओम देवासुरगणाध्यक्षाय नमः ओम देवासुरगणाग्रण्ये नमः ओम देवादिदेवाय नमः ओम देवर्षये नमः ओम देवासुरपरप्रदाय नमः ओम देवासुरेश्वराय नमः ओम विश्वाय नमः ओम देवासुरमहेश्वराय नमः ओम सर्वदेवमयाय नमः ओम अचिन्त्याय नमः ओम देवतात्मने नमः ओम आत्मसंभवाय नमः ओम उद्भिदे नमः ओम त्रिविक्रमाय नमः ओम वैद्याय नमः ओम विरजाय नमः ओम नीरजाय नमः ओम अमराय नमः ओम ईड्याय नमः ओम हस्तीश्वराय नमः ओम व्याघ्राय नमः ओम देवसिंहाय नमः ओम नरसभाय नमः ओम विबुधाय नमः ओम अग्रवराय नमः ओम सूक्ष्माय नमः ओम सर्वदेवाय नमः ओम तपोमयाय नमः ओम सुयुक्ताय नमः ओम शोभनाय नमः ओम वज्रिणे नमः ओम प्रसानां प्रभवाय नमः ओम अव्ययाय नमः ओम गुहाय नमः ओम कांताय नमः ओम निजसर्गाय नमः ओम पवित्राय नमः ओम सर्वपावनाय नमः ओम शृंगिणे नमः ओम शृंगप्रियाय नमः ओम बभ्रवे नमः ओम राजराजाय नमः ओम निरामयाय नमः ओम अभिरामाय नमः ओम सुरगणाय नमः ओम विरामाय नमः ओम सर्वसाधनाय नमः ओम ललाटक्षाय नमः ओम विश्वदेवाय नमः ओम हरिणाय नमः ओम ब्रह्मवर्चसे नमः ओम स्थावरपतये नमः ओम नियमेन्द्रियवर्धनाय नमः ओम सिद्धार्थाय नमः ओम सिद्धभूतार्थाय नमः ओम अचिन्त्याय नमः ओम सत्यव्रताय नमः ओम सुतये नमः ओम व्रताधिपाय नमः ओम पराय नमः ओम ब्रह्मणे नमः ओम भक्तानां परमागतये नमः ओम विमुक्ताय नमः ओम मुक्ततेजसे नमः ओम श्रीमते नमः ओम श्रीवर्धनाय नमः ओम जगते नमः ओम शिवाय नमः। शंकर भगवान की बोलिए। राष्ट्राधिवर्य मंत्र शिरोमणि वचन सिंह सदगुरु भगवान राष्ट्राधिवर्य डॉक्टर बसंत विजय जी महाराजा की।